ओं धवलनिराजितचन्द्रमध्ये निषण्णं करधृतवरपाशं साभयं साङ्कुशं च अमृतवपुषमिन्दुक्षीरवर्णं त्रिनेत्रं प्रणमत सुरवन्द्यं मंसुसंवादयन्तं सर्वदमदरसाद्रं चन्द्रवह्निरगनेत्रं स्वकर्कलितमुद्रावेदपाशाक्षमालां स्फटिकरजतमुक्ता गौरमीशं नमामि। ये पठ्यताम् एवं वाद्यः स्मृता मंत्रः सर्वे यमितेजसः अधिकारं प्रकुर्वन्ति सर्वस्य जगतः प्रिये मुच्यन्ति च संसारात् योजयन्ति परे शिवे धर्मित्वात् तेन मंत्रा इति स्मृता। मननत्राणधर्मित्वात् तेन मन्त्रा इति स्मृता। अस्य मन्त्राणाम् आदौ व्युत्पत्तिः कार्यं किं भवति अधिकारे नियुज्यते तदनन्तरं मननत्राणधर्म एवं भवति मननत्राणधर्मत्वं मन्त्राणाम्। अग्रे तस्मात् सर्वगता मंत्रः सर्वदास्ते त्रितत्वजः सर्वदा अस्ति त्रितत्वजः। अच्छा केवल शक्त्यात्मरूपास्तु नित्यानुग्रहस्तुतिनः। अच्छा तस्मात् सर्वगत मन्त्राणां सर्वव्यापकत्वं तस्मात् सर्वगता मंत्र सर्वदास्ते त्रितत्वजः। तस्मात् सर्वगता मंत्र सर्वदास्ते त्रितत्वजः तत्त्वजा त्रितत्त्वजा त्रितत्त्वम् अत्र यद्यपि शिवशक्ति आत्मा इति प्रोक्तं तर्हि तत्र आत्मा इति त्रिकशास्त्रे अन्यत्र यत् नरः प्रोक्तं शिवशक्ति नरः इत्येव इह अपि ग्रहणीयम्। त्रितत्त्वात्मजं शिवतत्त्वं शक्तितत्त्वम् आत्मतत्त्वम्। प्रभावाश्च शिवदाशी महारका मात्रा हि फलदा भोग मोक्ष प्रदायिनः। स्पष्टं भोग मोक्ष प्रदायिका तेषां सर्ववेदित्वं सर्वशक्तित्वमेव च तच्छिव समाख्यातं शक्तित्वं सर्वकर्तृका शक्तित्वं सर्वत्र फलदायकम्। ध्यानं तथा मुद्रा अनंत मंत्रो ध्यानम तथा मुद्रा साधनं शास्त्रचोदितम्। एतावता अस्माभिः यः पठितम् आसीत् मंत्र मुद्रा तथा ध्यानम जी साधनं च साधनं शास्त्रचोदितम् शास्त्र प्रेरितं शास्त्रोक्तं यत् साधनं मंत्र मुद्रा ध्यानम अद्य अध्येष्यामः। एतच्च त्रयं प्रपञ्चतो दर्शयति दीक्षामण्डलसंस्कारं यजनं जपनं तथा क्रिया तथा लेख्यं ध्यानधारणयोः क्रियाः बन्धस्तथा योगो यजनं तु प्रियैकता एवं समाख्याः सर्वत्रैवाधिकारिणः भोगे चेत् शिवं परम पद विश्रांति वसतो परम पद विश्रांति तदत भुक्तिं मुक्तिं द्वयमपि
यदत अद्वै अद्वैतम असमम जगत्राणात् नेत्रम निखिल मनुचक्र प्रभु परम श्री तज्जयति परबोधमयम् तंत्रे स्वराचार्य वर्य श्री क्षेमराज विरचित नेत्रोद्योते एकविंशोऽधिकारः। यस्य किञ्चित् टीका अपि पठ्यते। नेत्रोद्योते नेत्रोद्योत टीका उद्योत पठ्यताम्। दीक्षा च मंडलम च संस्कारश्चाधिवासाद्यात्मेति समाहारः। दीक्षा च मंडलश्च मंडलम च संस्कारश्चाधि साध्यात्मेति समाहारः। वेक्ष्यं यन्त्रम् एतन्तो मंत्रस्य प्रपंचः। मंत्रस्य प्रपंचः मंत्रस्य प्रपंचः मुद्रा ध्यान धारणा ध्यान प्रपंचः मुद्रा बन्धश्चित्तेकाग्र्यात्मयोगाय योगो योजनायै पर्यवस्ति इत्येतद् मुद्रत्वेन तं क्रियैकमन्त्र साधन नाडी संधान परमीकरण रूपा तृतीयस्यापि प्रपंचः। हम मंत्राणां त्रित्वम् उपाद्यो उपसंहरति। कहा ख्याता सर्वत्राधिकारिणः अनुसारेण भोग मोक्षयोर्भोगे चेति शिवम् व्याप्तेः परमात्म विश्रांति वसतो द्वैतमसमं जयति मृतमयम्। एकविंशोऽधिकारः। एकः अधिकारः अवशिष्टः। किञ्चित् ये नागच्छति भवतां मित्रः कृष्णन् वी महोदयः कथयति गुरुवासरतः आगमिष्यामि। एकवारं सन्धीयतां कदाचित् एकविंशति दिनाङ्के तत्र वेदचर्चा दिनाङ्क एकविंशति दिनाङ्कं यावत् अच्छा वेदचर्चा भवति तदनन्तरं श्रवणम्। अच्छा तो एकविंशाधिकारः समाप्तम्। जी समाप्तम्। ठीक इदानीं लक्ष्मीतन्त्रम् अस्माभिः कियत्पर्यन्तम् अधीतम् आसीत्? लक्ष्मीतन्त्रम् ओम स्फटिकरजतवर्णं मौक्तिकीमक्षमालाम् अमृतकलशविद्यां ज्ञानमुद्रां कराग्रे दधतमुरुगकक्षं चन्द्रचूडं त्रिनेत्रं विदधविविधभूषं दक्षिणामूर्तिमीडे
दक्षिणामृतये तुभ्यं वटमूलनिवासिने विहनैकनिरताङ्गाय नमः रुद्राय शम्भवे। द्वितीयोऽध्यायः प्रचलति। लक्ष्मीतन्त्रस्य पृष्ठसङ्ख्या 20। ऐश्वर्ये योज्यन्त्येके तत्तेजस्तत्त्वको विदः इति पञ्चगुणाः एते ज्ञानस्य श्रुतयो मलाः। 35तमः श्लोकः। मम वाय्स् सम्यक् न आयाति। द्वितीये अध्याये 35तमः श्लोकः। षाड्गुण्यम् चैतन्यवमोऽध्याय आगतः। पृष्ठसङ्ख्या 20। बहु कोलाहलः भवति। पंखा एव चलति। जो बहुताग्रे पठ्यते। ज्ञानाद्यः षड्गुणा ये ते दारुण्यं मम तद्वपुः यतित्थं शिक्षाया ममायुधतमी कला। अशुद्धात्मकूटस्थया क्रोडीकृतोऽखिलः दास्यामि सुरेश्वरः। न विव्यक्ताषाढगुण्यक्रममुज्ज्वलम् रूपं रूपं पारमेश्वरम्।
कल्प कल्पनया हम्म, तो गुणो गुणोन्मेषक्रमः हम्म, मूर्तिकृतगुणश्चेति त्रिधा हम्म, मार्गोऽयमद्भुतः। हम्म, षण्णां यान्याहुर्ज्ञानादीकानि वै हम्म, समासव्यासतस्तेषां चतुरात्म्यं विविच्यते। हम्म, गुणानां तद्युगत्रयं हम्म। विभक्ता शान्तायाश्चातुरात्म्यता। भवता को पठ्यते द्वितीय अध्यायस्य द्वितीय अध्यायस्य एकचत्वारिंशत् तमः श्लोकः। समस्त व्यस्त भेदेन गुणानां तद्युगत्रयं विवक्षते यदा सामे शान्तायाश्चतुरात्म्यता। त्रिपुरा किं प्रोक्तं शुद्धाशुद्धात्मको वर्गस्तया क्रोडीकृतोऽखिलः तत्र शुद्धमयं मार्गं व्याख्यास्यामि सुरेश्वर। ज्ञानाद्या षड्गुणा एते षाड्गुण्यं मम तद्वपुः। ये अस्माभिः षाड्गुण्यं ज्ञान बल क्रिया वीर्य इत्यादीनां षड्गुणानाम् अस्मिन् अधीतम् हरिबुद्धसंहितायाम्। उद्यतीर्थं सशिक्षाद्या मम अयुततमी कला। मम अयुततम दशसहस्रतमा कला इत्थम् उद्यति सशिक्षायाः अयुततमी कला उद्यते। शुद्ध शुद्धात्मको वर्गस्तया क्रोडीकृतोऽखिलः तत्र शुद्धमयं मार्गं व्याख्यास्यामि सुरेश्वर। तो तस्मिन् अयुततमायां कलायां शुद्धः और अशुद्धात्मकः वर्गद्वयं क्रोडीकृतः अन्तर्भूतम्। तत्रादौ शुद्धमयं मार्गं व्याख्यायते अभिव्यक्तान् अनभिव्यक्तान् षाड्गुण्यक्रमोज्ज्वलाम् अलम्बितचतुरूपं रूपं तत् पारमेश्वरम्। शुद्धं मार्गं किं? यत्र षाड्गुण्यक्रमम् अभिव्यक्तं वा अनभिव्यक्तं वा अभिव्यक्तं स्फुटीभूतं और भगवती बीजतया निगृहीतं तत् अनभिव्यक्तं षाड्गुण्यं। तो एनम् अवलंब्य चतुर्विधं रूपं यत् अवलंब्यते तस्य तत् रूपं पारमेश्वरम् अर्थात् परमेश्वर संबंधी रूपं भवति। गुणकल्पनयाध्यस्तो गुणोन्मेषकृतक्रमः मूर्तीकृतगुणश्चेति त्रिधा मार्गोऽयमद्भुतः। एक गुणकल्पनया अध्यस्तः गुणेभ्यः षड्गुणेभ्यः उन्मेषकृतः और ये मूर्तीकृत गुण। तो त्रिविधा मार्गः। एक गुणकल्पनया यस्मिन् गुणकल्पना कल्पनया यत् अध्यस्तः गुणानाम् उन्मेषेण यत् उपकृतः उन्मेषकृतः और तृतीयः मूर्तीकृत गुणः। गुणेभ्यः षाड्गुण्येभ्यः यद्वा त्रिगुणेभ्यः युगानि त्रीणि षण्णां या न्याहुर्ज्ञानादिकानि वै समासव्यासतस्तेषां चतुरात्म्यं विविच्यते। त्रियुगेषु षण्णां गुणानां ज्ञानैश्वर्य बल वीर्य ऐश्वर्य इत्यादीनां यत् ज्ञानादिकानि गुणानि सन्ति समासव्यासतः तेषां चतुरात्म्यं विविच्यते। समस्त व्यस्त भेदेन गुणानां तद्युगत्रयम्। षड्गुणानां समस्त आहत्य व्यस्त भेदेन गुणानां तद्युगत्रयं विवक्षते यदा सामे शान्तायाश्चतुरात्म्यता। प्रथमे वासुदेवे षड्गुणक्रमस्य न स्फुटावभासः तदन्तरव्यूहेषु संकर्षणे किंचित् स्पष्टं भवति और वह संकर्षण प्रद्युम्ने पूर्णतया स्पष्टं भवति। एवं चतुर्व्यूहानां चतुर्युगानां गुणानां समन्वयः क्रियते। आकृतिरनवेक्ष्यापि गुणानां कल्पना कृतं चातुरात्म्यमिदं प्राहुः शान्तायास्तत्त्वचिन्तकाः।
शान्तातिशान्ताद् उन्मेषो मम रूप युगत्रये। युगत्रये ये शान्तः अतिशान्तः शान्तातिशान्ताद् उन्मेषो मम रूप युगत्रये क्रमव्यक्तं तदाद्यं मे चातुरात्म्यम् अमूर्तिमत्। अंतरंगम निर्देशम निस्सत्तम सत्वमव्ययम सच्चिन्मात्राख्य उन्मेषः साध्या में शांतता अच्युति ही। ये शांतता मूर्ति ही शांता अतिशांता यत शांता मूर्ति ही भवति अंतरंगम अनिर्देश्यम अंतरंगम निर्देष्टुम अशक्याः निस्सत्तं तस्य सत्वमव्ययम निस्सत्तम निस्सत्तम किम निस्सत्तम निस्सत्वम सत्वम अन्वयम निस्सत्वम सत्वम सत्वम अस्तित्वरहितं निस्सत्वम अस्य टीकायां किं लिखितं निस्सत्वम किञ्चित् सत्वम अव्ययम। ये सत्तायाः यद्वा पृथक् तस्याः सत्ता न भवति। निस्सत्तम सत्वम अव्ययम सच्चितमात्राख्य उन्मेषः साध्या में शांतता च्युति ही। शांता शांतता यद्वा शांता कला ईदृशी भवति। व्यक्त ज्ञान बलाख्यायां पूर्वं संकर्षणात् मुनि तिलकालकवत् सर्वो विकारो मयि तिष्ठति। तिलकालकवत् तिलवत् सूक्ष्मः कालवर्णस्य बिंदु विशेषो अत्यल्प परिमिते क्वचित् कोणे दृश्यते तद्वत् व्यक्त ज्ञान बलाख्यायाम एतावता अंतरंगम निर्देशम भवति अव्यक्तम अंतरंगम। यदानीं ज्ञान बल इत्यादीनां ज्ञान बल यशः वीर्य ऐश्वर्य इत्यादीनां षड्गुणानां यदानीं षड्गुणानां व्यक्तिर्भवति स्फुटतया भासं भवति तदानीं संकर्षणात्मनि अव्यक्तं वासुदेवे यदानीं व्यक्तं तदानीं संकर्षण संकर्षणे व्यक्तं। तो संकर्षणे तिलकालकवत् सर्वः यद् विकारः भवति परिणामितं भवति तत्सर्वं मयि तिष्ठति भगवती तिष्ठति। संकर्षणे संकर्षणेऽपि कार्ष्ण्येन तस्य एतेषां व्यक्तिर्न भवति किंचित् तिलकवत् कस्मिंश्चित् अंशविशेषे एतेषां व्यक्तिर्भवति। तन्मां संकर्षणात्मानं विदुर्ज्ञानबले विद्वाः स्वयं गृह्णामि कर्तृत्वम् उन्मिषन्ति ततः परम्। प्रद्युम्न इति मामाहुः सर्वार्थद्योतिनीं तदा युगं प्रस्फुरितं रूपं तस्मिन्नैश्वर्यवीर्ययोः ततस्तस्या क्रियाशक्त्या लब्धावेशा चिकीर्षया अनुरुद्धाख्यां लम्भिता तत्त्वकोविदैः। तो तिलका अलगवत् तिलक किंचित तिलकवत् तस्मिन् कस्मिंश्चित् क्षुद्र देशे यत् तत्सर्वं विकारं ज्ञान स्फुटतया व्यक्तं षाड्गुण्यं मयि अर्थात् भगवती तिष्ठति तदानीं संकर्षणमूर्तिर्भवति। प्रद्युम्न स्वयं गृह्णा ज्ञानबले बुधः संकर्ष तन्मां संकर्षणात्मानं विदुर ज्ञानबले बुधः स्वयं गृह्णा विकर्तृत्वम् उन्मिषन्तीं ततः परं संकर्षणात् प्रद्युम्न इति मूर्तेः उन्मेषः भवति। प्रद्युम्न इति मामाहुः सर्वार्थद्योतिनीं यदा युगं प्रस्फुरितं रूपं तस्मिन् ऐश्वर्यवीर्ययो। अत्र संकर्षणे ज्ञान बलं संकर्षणे ज्ञानं भवति बलं च भवति। वासुदेवे सर्वं षाड्गुण्यं अंतरंगतया स्थितं भवति। वासुदेव संकर्षणे ज्ञानबले प्रद्युम्ने ऐश्वर्यं वीर्यं च भवति। प्रद्युम्न इति महामाहुः सर्वार्थद्योतिनीं तदा
युगं प्रस्फुरितं रूपं तस्मिन् ऐश्वर्यवीर्ययोः युगं प्रस्फुरति कस्मिन् प्रद्युम्ने ततस्तस्या क्रियाशक्त्या लब्धावेशा चिकीर्षया युज्यमाना निरुद्धाख्यां लंबिता तत्त्वकोविदैः। तदनंतरम क्रिया और क्रिया शक्ति ही ततः अर्थात कस्मिन् अनिरुद्धे अनिरुद्धे क्रियाशक्ति ही आवेशं प्राप्य चिकीर्षया विश्वादि चिकीर्षया युज्यमाना अनिरुद्धाख्यां लब्धतां तत्त्वकोविदे। अनिरुद्धस्य अनिरुद्धस्य प्रस्फुरणे अनिरुद्धस्य प्रस्फुरणे क्रियाशक्त्याः उन्मेषः भवति। तत्र तद्गुणयुग्मं तु मम रूपत्तयो उच्यते अतो ज्ञानबले देव संकर्षण उदीर्यते। अस्य संक्षेपः किं? ज्ञानबले संकर्षणे ज्ञानबले, ऐश्वर्य वीर्ये अनिरुद्ध प्रद्युम्ने, शक्तिः तेजश्च अनिरुद्धे। एवं वासुदेव संकर्षण प्रद्युम्न निरुद्धे वासुदेवे सर्वेषां षड्गुणानां अव्यक्त रूपेण स्थितिर्भवति। ऐश्वर्यवीर्ये प्रद्युम्नो निरुद्ध शक्ति तेजसी आद्यस्त्वभिन्न षाड्गुण्यो आद्यस्तु अभिन्न षाड्गुण्यो ब्रह्मतत्त्वा अपृथक् स्थितौ। स्पष्टं जातम्? जी संकर्षण प्रद्युम्न वासुदेव संकर्षण प्रद्युम्न निरुद्ध इत्यत्र षाड्गुण्यानां विन्यासः कथं भवति? एकोप्यनुनय उदर्या औदार्य क्रौर्य शौर्यादिभिर्गुणैः नट प्रवर्तते यद्वद्द्वेषचेष्टादिभेदवान् तो एकस्मिन्नेव एतेषां ज्ञानबल इत्यादीनां स्थितिः कथं भवति? तो स एव एतान् आदाय एक एव भगवान् वासुदेवः किं करोति? यत् ऐश्वर्यवत् नटवत् एकोपि अनुनय औदार्य अनुनयः भवति विनीतः औदार्यः क्रौरः शौर्यः इत्यादिभिर्गुणैः नटवत् प्रवर्तते यद्वद् द्वेषचेष्टादिभेदवान् द्वेषचेष्टा इत्यादिभिः अनुनय विनयः औदार्य क्रौर्यं शौर्यम् इत्यादिभिर्गुणैः एक एव भगवान् वासुदेवः प्रवर्तते। अयमेव विभागः विश्वतेजस्प्राज्ञतुर्यनामभिर्निर्दिष्टः। वासुदेव संकर्षण प्रद्युम्न अनिरुद्ध विभागः माण्डूक्योपनिषदि अवस्थात्रय रूपेण निर्दिष्टः। तद्वदेकापि सैवाहं ज्ञानशक्त्यादिभिर्गुणैः संकर्षणादि तद्भावं भजे लोकहितेप्सया। तद्वद एकापि सैवाहं, ये लक्ष्मी ब्रूते, लक्ष्मी कथयति, महालक्ष्मी भगवती। तद्वद एकापि सा एव अहं ज्ञानशक्त्यादिभिर्गुणैः संकर्षणादि सद्भावं भजे लोकहितेप्सया। यथा शैलूषः अनुनय क्रौर्य शौर्य औदार्यादि गुणान् आसाद्य शैलूष नटवत् चेष्टते तद्वत् एका अहं, ये महालक्ष्मी भगवती कथयति, तद्वत् सा अहम् एकापि ज्ञानशक्त्यादिभिर्गुणैः संकर्षणादि सद्भावं भजति। किमर्थं? लोकहितेप्सया, लोकानाम् अनुग्रहाय। क्रमशः प्रलयोत्पत्ति स्थितिभिः प्राण्यनुग्रह प्रयोजनमथान्यच्च शास्त्र शास्त्रार्थ तत्फलैः दशा तुर्य सुषुप्ताद्याश्चतुर्व्यूहेऽपि लक्षयेत्। विभो अनन्तरूपस्तु पद्मनाम मुखो विभो तो एवं शास्त्र शास्त्रार्थ यत् फलम प्रयोजनम इत्यादि प्रलय उत्पत्ति स्थिति इत्यादि रूपेण प्राणिनाम अनुग्रहार्थम अहमेव महालक्ष्मी नाना रूपम अंगीकरोमि। अनिरुद्धस्य विस्तारो दर्शितस्तत्र तस्य सात्वते। सात्वत संहितायाम् अनिरुद्धस्य विस्तारः प्रोक्तम्। अर्चापि लौकिकी यासा भगवद्भावितात्मनाम् मंत्रेश्वरन्यासात् सापि षाड्गुण्य विग्रह। सापि सा नाम सा अर्चा अर्थात तस्य अनिरुद्ध व्यूहः मंत्रेश्वर न्यासात् सापि षाड्गुण्य विग्रह। अत्र मंत्रेश्वर
मंत्र मंत्रेश्वर इत्यादीनां सापि षाड्गुण्य विग्रह परादि अर्चावसानेस्मिन् मम रूप चतुष्टये तुर्यादि अवस्था विज्ञेयातीयं शुद्ध पद्धति तो परादि अर्चावसाने अस्मिन् मम रूप चतुष्टये जागृत स्वप्न सुषुप्ति इत्यादि रूप इत्यादीनां वास संकर्षण प्रद्युम्न अनिरुद्ध इत्यादि इति रूप चतुष्टये तुर्यादि अवस्था विज्ञेया इति यम शुद्ध पद्धति ही षाड्गुण्य विग्रह सा भगवती भगवद भावितात्मनाम ये भगवद भक्ताः सन्ति लौकिक्याम अर्चायाम और अवस्थात्रय विवेकी भी सा मूर्ति ही तुर्यादि अवस्था विज्ञेया तुर्या आदि येषाम अर्थात जागृत स्वप्न सुषुप्ति तुर्या इति यम शुद्ध पद्धति एतावता शुद्ध पद्धति मीमांसिता ईषद भेदेन विज्ञेयं तद्व्यूह विभवान्तरं शुद्धेतरं तथो मार्गम मम शक्र निशामय। तो हे शग्रे इंद्र लक्ष्मी संवादः अत्र वर्तते। इंद्रेण इंद्र यदानीं श्रिया भ्रष्टः जातः तदानीं तेन इंद्रेण भगवती आराधिता भगवती प्रसन्ना च स्वकीयं रूपम् अर्थात स्वकीयं रहस्यम् इंद्राय विज्ञापितवती। शुद्ध मार्ग प्रकाशो नाम द्वितीयोऽध्यायः इदानीं द्वितीयोऽध्यायः शुद्धेतरः अशुद्ध मार्गः। श्रीरुवाच नित्य निर्दोष निस्सीम कल्याण गुणशालिनी अहं नारायणी नाम सा सत्ता वैष्णवी परा। तो भगवती श्री कथयति नित्य निर्दोष निरवध्य निस्सीम सीमादि अनंत रूपा यद्वा निस्सीम कल्याण एवं संन्यासेन एवं समासेन निस्सीम कल्याण गुणशालिनी अनंत कल्याण गुणादिवती कल्याण गुणोपेता कल्याण गुणशालिनी अहम सा परा वैष्णवी सत्ता नारायणी नाम। अत्र नारायणम् इत्यस्मिन् ये ङीष स्त्री प्रत्ययः अस्मिन्नपि वर्तते जी। अन्ये पंजाबी गुणा निरूपित स्वरूप गुणभूताः इत्यर्थः इत्थं विभागो नारायणी नाम। अच्छा देशात् कालात् तथा रूपात् परिच्छेदो न मे स्मृतः इदानीं निस्सीमत्वं देशात् परिच्छेदः मम देशात् कालात् रूपात् रूप नाम वस्तुः देशतः कालतः और रूपतः मम परिच्छेदः नास्ति न मे स्मृतः संवित्तिरेव मे रूपं सर्वैश्वर्यादि को गुणः ऐश्वर्यादि गुणवान् यत् मे रूपं तत्र शुद्ध संवित्ति अर्थात स्वसंविदाकारतया संवित मात्र एव मम रूपं वर्तते। स्वस्वातन्त्र्यवशेनैव विभागस्तत्र वर्तते विज्ञान ऐश्वर्य शक्त्यात्मा विभागो यः स ईरितः विज्ञान ऐश्वर्य शक्तीनाम् उन्मेषस्त्वपरोधुना अतर्क्याया ममोद्यत्या नियोगा नरहया सदा इच्छया न्यकृतं रूपम् आसीत् ज्ञानादिके त्रिके यथैव अक्षुरसः स्वच्छो गुणत्वं प्रतिवद्यते। तो मम यत् रूपम संवित्ति ही मम रूपम सर्वैश्वर्यादिको गुणः और मम संवित्ति ही मम रूपम कथम स्वस्वातंत्र्य वशेनैव विभागस्तत्र वर्तते। स्वस्वातंत्र्यं स्वस्वातंत्र्यात् एव तत्र विभागः वर्तते। यथा कश्चित् स्वतंत्रः स्वयं स्वतंत्रः और अन्य स्वयं नाना रूपं गृह्णाति स्वातंत्र्येणैव केनापि अप्रेरितः तो तद्वत् विज्ञान ऐश्वर्य शक्त्यात्मा मम मयि एकस्मिन् स्वसंविदाकारे संविद शक्ति रूपे विज्ञान ऐश्वर्य शक्त्यात्मा विभागः स्वस्वातंत्र्यवशादेव वर्तते। स्त्रियः सती सा तौ मे पुंसाौ ये चण्ड्य सप्तशत्यां किं वर्तते मूर्तिरहस्य एका सती प्राधानिके रहस्य प्राधानिके वर्तते
स्त्रिय सतीता त उमे पुंसाहो पश्यत् दक्षन्वान् न विचेतदन्धः। अस्य अस्मिन् किं वर्तते? एवं युवतयः सद्यः पुरुषत्वं प्रपेदिरे चक्षुर्मन्तो नु। तो जी तत्सर्वम् एवं युवतयः सद्यः पुरुषत्वं परि एका युवती महालक्ष्मी आसीत्, सा एवं त्रिविधा जाता, सा त्रिविधा एकैकस्य युग्मं जातं, तद्भवति स्वस्वातन्त्र्यवशात्। तो विज्ञान ऐश्वर्य शक्त्यात्मा यह विभागः वर्तते तत् स्वस्वातन्त्र्यवशात् एव भवति। संविदात्म वस्तुतस्तु भगवती संविदात्मिका एव, संवित्तिरेव जी भगवत्या रूपम्। विज्ञान ऐश्वर्य शक्तीनाम् उन्मेषस्त्वपरोधुना अतर्क्याया ममोद्यत्या नियोगा नरहया सदा इच्छया अन्यत् कृतं रूपम् आसीद् ज्ञानादिके त्रिके यथेवेक्षुरसः स्वच्छो गुणत्वं प्रतिपद्यते। यथा स्वच्छः इक्षुरसः गुणादि नाना रूपं प्रतिपद्यते तद्वत् शुद्ध संवित् रूपस्य एव स्वशक्त्या विज्ञान ऐश्वर्य शक्तीनाम् उन्मेषात् किं भवति? इच्छया अन्यत् कृतं रूपम्, इच्छया स्वेच्छया ज्ञानादि ज्ञान बल ऐश्वर्य इत्यादि रूपं गृह्णाति। तत्र ज्ञानादि रूपेषु त्रिगुणानाम् अन्वयः नियोगः अग्रे मीमांस्यते। यद्वत् स्वच्छमयं ज्ञानं सत्वतां प्रतिपद्यते। ज्ञानं सत्वप्रधानात् ज्ञानं स्वच्छमयं भवति। रजस्त्वं च ममैश्वर्यं तमस्त्वं शक्तिरप्युत। ऐश्वर्यं रजोगुणात्मकं भवति, शक्तिः तमोगुणी भवति। एते त्रयो गुणा शक्र त्रैगुण्यम् इति शब्दते। अब ये त्रैगुण्यम् अत्र षाड्गुण्यम् इत्यस्मात् पृथक् वर्तते। एते त्रयो गुणा शक्र त्रैगुण्यम् इति शब्दते। रजः प्रधानं तत्सृष्टौ त्रैगुण्यं परिवर्तते। रज इत्यादि सृष्टि और सत्वं पालने संहारे, तमः इत्यादि त्रैगुण्यम रज प्रधानम तत्सृष्टौ स्थितौ सत्व प्रधानम और संगतौ तमोमुखम। तो तत्सर्वम अहमेव अहम संविदमयी पूर्वा व्यापिन्यपि पुरंदर अधिष्ठाय गुणान् सृष्टि सिद्धसंहारकारिणी निर्गुणापि गुणानेतान् अधिष्ठाय आत्मवांछया चक्रम प्रवर्तयामि एका सृष्टिरत्यंत रूपकम्। तो त्रिषु तीन गुणान् आसाद्य अहमेव सृष्टिसंहारकारिणी शक्ति और स्वतः अहम निर्गुणापि। गुणत्रया अतीता गुणातीता अपि गुणान् एतान् अधिष्ठाय आत्मवांछया स्वेच्छया चक्रम प्रवर्तयामि। सृष्ट्यादि चक्रम यद् भवति तत् प्रवर्तयामि। एका अर्थात अन्येषां कस्यापि अन्यस्य कस्यापि साहाय्यं विना एव। विधाद्वयं समास्थाय ज्ञानयोगे तु युगत्रये शुद्धेतर विभागेन किमर्थं त्वं प्रवर्तसे। शक्रः कथयति कि विधाद्वयं समास्थाय ये ज्ञानादि युगत्रयेषु यत् पुरा शुद्ध विभागाः अशुद्ध विभागाः तो तत् भवत्या किमर्थं प्रवर्तते। विधयोरनयो पद्मे सम्बन्धः कः परस्परम् एतत् पृष्टा मया ब्रूहि नमस्ते पद्मसंभवे। तो शक्रः कथयति इत्थं विभागोऽपि मदिच्छा कृते अपरः अशुद्धात्मक त्रैगुण्य सृष्टौ अन्य उन्मेषः ज्ञानादि त्रिरूपं सत्वादि त्रिकात्मना अन्यथा कृतमासीदिति तदेवाह त्रैगुण्य। अच्छा, पूर्वं षाड्गुण्यस्य उक्तत्वात् अत्र निर्गुणपदस्य सत्वरजतमो रूपं मिश्रगुणरहिता इत्यर्थः। आत्मवाञ्छया जगत्सृष्ट्यादौ लीलयेव प्रयोजनं। यथा भगवान् बादरायणः लोकवत्तु लीला कैवल्यम्। ये लोकवत्तु लीला कैवल्यम ज्ञानीनां व्यवहार विषये भवति। अत्र भगवत्या प्रसंगे भगवती किमर्थं करोति? आत्मेच्छया। यत् आत्मेच्छया करोति आत्मेच्छया लोकवत् मुह्यन्ति अत्र महान्तोऽपि तत्त्वं शृणु तथापि मे ईशितव्य भावेन परिवर्ते सदा अहम्। तो ये तत्व यत् शुद्ध शुद्धेतर यद् विभागः भवति
तत् किमर्थं भवति इति शक्रेण पृष्टा भगवती कथयति। अत्र महान्तः अपि विद्वांसः अपि अस्मिन् विषये मुग्धा भवन्ति, सम्यक् स्पष्टतया न जानन्ति। अत एव तो अहमेव एका अहमेव ईशितव्यभावेन परिवर्ते। अहमेव ईशितव्य ईशः ईशः ईशा ईट ईशने ईशः और नियंता ईशितव्यः नियम्यः। तो नियम्य नियंत्र भावेन अहमेव एकला परिवर्ते। ईशो नारायणो ज्ञेय ईशता तस्य चाप्यहम्। कथम एवं कथम भवति? नारायणः ईशः, जी ईशः नारायणः और तस्य अहम ईशता। तस्य ईशन व्यापारे व्यापार संबंधी शक्ति अहम ईशता। ईशितव्यं तु विज्ञेयं चिदचित् च पुरंदर। ईशः नारायणः, तस्य ईशना शक्तिः अहमेव, और यत् किमपि चिदचित् तद्व्यतिरिक्तं वर्तते तत्सर्वम् ईशितव्यम्। अर्थात् तस्य यथा अंतर्यामी ब्राह्मणे अंतर्यामी अंतः प्रविश्य नियमति, तो यत् चित् अचित् यत् किमपि वर्तते तत् ईशितव्यम्। तो ईशितव्यम् ईश तत्र उभयत्र अहमेव ईशे ईशितव्य भावेन परिवर्ते सदा हि अहम्। चित् शक्तिस्तु परा तत्र भोक्तृतां प्रतिपद्यते भोग्योपकरण स्थान रूपं त्यक्त्वा अचित पदम्। चित् शक्ति यदा पूरा मम स्वरूपम संवितेव इति प्रोक्तम, तो सा संविद रूपा चित् शक्ति भोक्तृतां प्रतिपद्यते। सा एव स्वस्मिन् भोक्तृभोग्य विभागं कल्पयति। भोग्योपकरण स्थानं तस्या अचित पदम्। अतः यदा पुरा प्रतिज्ञातं भगवत्या यदि ईशितव्य भावेन अहमेव वर्ते तत् कथं भवति? यत् चित् शक्तिः भोक्तृतां प्रतिपद्यते और भोग्योपकरण स्थान रूपम अपि प्रतिपद्यते। भोग्योपकरण स्थान रूपम अचित पदम भवति। अनाद्यया समाविद्धा सा चित् शक्तिरविद्यया मत प्रवर्तितया नित्यं चित् शक्तिर्भोक्तृतां गता। तो सा चित् शक्तिः पराशक्तिः भोक्तृतां कथं प्राप्ता? अनाद्यया समाविद्धा सा चित् शक्तिरविद्या अविद्यायाः संयोगेन सा अनादि समाविद्धा अनाद्यया अविद्यया समाविद्धा अविद्याया विद्धा भवति, संपृक्ता भवति मत प्रवर्तितया नित्यं। तो सा अविद्या कथं प्रवृत्ता? मत प्रवर्तिता, भगवत्या महालक्ष्म्या स्वयं प्रवर्त्यते। स्वयं प्रवर्तितया नित्यं चित् शक्तिः सा भोक्तृतां गता। भोक्तृतानाम् अचित् पदं प्राप्नोति। अहं ममत्व संबंधात् अद्वयचित् स्वेनाभिमन्यते अविद्या सा तिरोभावं विद्यया याति वै यदा। तो यदा सा अविद्या विद्यया तिरोभावं याति तदानीं किं भवति? अहं ममत्व संबंध अद्वयचित् स्वेनाभिमन्यते। यतो हि तत्र चैत्य विभागः चैत्य चित् भोक्तृ विभागः तत्र न भवति, अचित् पदं न भवति। अतएव तस्य प्रतियोगी अहं भावः भवति। अहं ममत्व संबंधात् संबंध अद्वय चित्त स्वेनाभिमन्यते। यदानीं सा अविद्या विद्यया तिरोभावं भजते तदानीं सा अहं ममत्व संबंधात् अद्वय चित् रूपेण अवतिष्ठते। चित् शक्ति निरभिमाना तदा मदभावमेष्यति तां विद्यां शुद्धमार्गस्तां परव्यूहादिरूपिणीं प्रवर्तयामि कारुण्यात् ज्ञानसद्भावदर्शिनी रक्षकभावोऽयं संबंधो विधयोर्द्वयो विधा रक्षति शुद्धाद्या रक्षते च विधापरा एतत्ते कथितं शुक्रः किं भूय श्रोतुमिच्छति। तो सा शुद्ध विद्या निरभिमाना चित् शक्तिः निरभिमाना तद्भावं मद्भावमेष्यति। यावत् चित् शक्तिः अभिमाना नाम अहं ममत्व संबंधात् अद्वय चित्
स्वसंविदाकारा यदानीं भवति तदानीं तस्याः अचित् पदस्य प्रतियोगित्वं भवति। अचित् पदस्य प्रतियोगित्वं कदानीं भवति? यदानीं विद्यया अविद्या तिरोभावं भजते, तिरोधीयते, अर्थात तिरोभावः अत्र यतोहि अविद्या अपि भगवत्या एव प्रवृत्ताः, अतएव अस्याः एकान्ततः नाशः न भवति, किन्तु तिरोधानं भवति। विद्यया अविद्यायाः अविभवः भवति, यत् वैष्णवशास्त्रेषु यद् मन्यते तदैव इहापि अस्मिन् तन्त्रेपि लिखितं वर्तते। प्रवर्तयामि कारुण्यात् ज्ञान सद्भावदर्शिनी रक्ष रक्षक भावोऽयं संबंधो विधयोर्द्वयो। उभयोः रक्ष रक्षक भाव, एकः रक्षकः भवति, अपरः रक्षः भवति। विधा रक्षति शुद्धात्मा, रक्षते च विधा। एका विधा शुद्धात्मा यत् शुद्धाद्या रक्षकः भवति और रक्षः भवति अपरा, अर्थात अशुद्धा रक्षः भवति। एतत्ते कथितं शक्र किं भूय श्रोतिमिच्छति। शक्रः कथयति ईशितव्य भावेन किमर्थं त्वं प्रवर्तसे, ईशितव्यं कियद्भेदं किं रूपं तत्र मे वद। यद्यपि पुरा प्रोक्तं तथापि स्थूणानि खनन न्यायेन किम ईशितं किम ईशितव्यं किम और ईशितव्यस्य अर्थात अचित पदस्य भेदः किं भवति इति अग्रे वक्ष्यति। स्वभावो नानुयोज्योऽयं मम नारायणस्य च ईशोऽहम् ईशितव्यो न स च देवः सनातनः। न नियन्ता नियामकः इति विवेकचूडामण्यां वर्तते। ईशोऽहम् ईशितव्यो न स च देवः सनातनः। तो स्वभावः अनुयोज्योऽयं मम स्वभावः, यत् प्रोक्तं नारायणस्य यत् ईशिता शक्तिर्वर्तते सा शक्तिः अहमेव इति भगवती श्री शक्राय उक्तवती। स्वभावो नानुयोज्योऽयं मम नारायणस्य च, मम स्वभावः और नारायणस्य च स्वभावः नानुयोज्यः, अस्य स्वभावस्य अन्यथा भावः न भवति। तो अहम नारायणश्च भगवान ईशिता, ईशः और ईशितव्यः नहीं। अहम ईशः, अहम ईशोऽहम् ईशितव्यो अहम ईशितव्य, अहमपि ईशिता, ईशः भगवान नारायणः ईशः, अहमपि ईशितव्यः नहि, मम अन्यः कश्चित् ईश्वरः नास्ति, और नारायणस्य सनातनस्य भगवतः देवस्य कश्चित् ईशितव्यः नास्ति। न नियन्ता नियामकः इति नियमः वर्तते। ईशितव्यं द्विधा प्रोक्तं चिदचिद् व्यतिरेकतः चिशक्तिर्भोक्तरूपात् सा च चिद्रूपधारिणी। ये 10 श्लोकम् आरभ्य 15 पर्यन्तं यत् संक्षेपेण प्रोक्तं तस्य इतः परं विस्तारः भविष्यति। ओम नारायणः परो व्यक्तादण्डमव्यक्तसम्भवम् अण्डस्यान्तस्तु मे लोकाः सप्तद्वीपा च मेदिनी। नारायण नमो नारायण। प्रणम्यन्ते। नारायण।